मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च सरल संस्कृत संभाषण यूट्यूब दृश्ये साम्प्रतं सुधर्मा श्रूयन्ताम् उत्तिका प्रहारः कर्नाल कांग्रेस पक्ष अनुदानकर्तनस्य अक्रम धन स्वीकरणस्य भ्रष्टाचारस्य च पक्षो वर्तते इति केन्द्र गृह सचिवः अमित शाह वर्यः गुरुवासरे कटुतया अटीकत। हरियाणा राज्य विधानसभा निर्वाचनं सन्निहितं विद्यते। अतः अन्त्योदय सम्मेलने भागं वहन् अमित शाह वर्यः विपक्ष मैत्रीकूटं विरुध्य वाचा आक्रामत्। सः कांग्रेस पक्षेण हरियाणा राज्यं भारतदेशं वा विवर्धयितुं न शक्यते। पक्षः हरियाणा जनानां परतः नास्ति एव, परमस्माकं पक्षः जनपरः जनप्रियश्च। मुख्यमंत्री मनोहर लाल खट्टर भारतीय जनता पक्षस्य जनकल्याणाय कार्यं कुरुतः स्तः। गतेभ्यः 90 वत्सरेभ्यः राज्ये भ्रष्टाचारः स्वजनपक्षपातश्च सम्पूर्णतया समापितः। न्यायालय सुव्यवस्थापि स्थापिता। अतः भारतीय जनता पक्षस्य मतं यच्छन्तु इति अवदत्। भाषणावसरे सः नरेन्द्र मोदेः नेतृत्वे अनुष्ठापिताः नैकाः योजनाः उदलिखत्। स्वर्णिम सिंहासने बालराम अयोध्या। अत्र श्रीराम मंदिरस्य गर्भगृहे अष्टपादोन्नते स्वर्णलिप्ते अमृतशिला सिंहासने बालरामस्य प्रतिमा प्रतिष्ठाप्यते इति श्रीराम जन्मभूमि तीर्थक्षेत्र न्यासस्य सदस्याः असूचयन्। राजस्थान से कुशलकर्मिणो सिंहासन रचनायां प्रवृत्ताः डिसेम्बर 15 दिनांकात् पूर्वं सिंहासनम् अयोध्याम् आगमिष्यति। एतत् सिंहासनम् अष्टपादोन्नतं त्रिपादपरिमितं दैर्घ्यं च वर्तते। गर्भालयस्य निर्माणकार्यं समाप्तं। डिसेम्बर 15 दिनाभ्यन्तरे भूस्तरस्य कार्यं समापयेत्। एतावता 80% कार्यं समाप्तम्। रक्षणं संग्रहश्च कष्टकरम्। अतः प्रतिष्ठित संस्थानाम् आश्रये तानि द्रवीकृत्य इष्टिकारूपेण परिवर्तन कार्यं प्रचलदस्ति इति न्यासस्य सदस्य अनिल मिश्रो सूचयत्। अक्षत पूजार्थं 100 क्विंटल तण्डुलार्थम् आदेशः प्रदत्तः। श्री बालरामस्य प्रतिष्ठा संदर्भे अक्षता पूजायां तदुपयुज्यते। ततः आराष्ट्रं श्रीराम भक्तिभ्यः वितरणं करिष्यते। 1 क्विंटल हरिद्राचूर्णं देशीय घृतायापि आदेशः प्रदत्तः। तण्डुले तयोः मिश्रणं कृत्वा अक्षताः निर्मास्यन्ते। नवंबर 5 दिनाङ्के कलशे श्रीरामस्य आस्थान पुरतः अक्षताः स्थाप्यन्ते। पाकिस्तान विरुद्ध न्यूजीलैंड गणः विश्ववल्लकन्दुक क्रीडां बेंगलुरु नगरस्य चिन्नस्वामी क्रीडाङ्गणे अर्थात 4 दिनाङ्के क्रीडति। श्रोतारा अग्रे श्रावः। भारतीय विविधाहारेण विश्वाय लाभांशः। नवदेहली। प्रधानमंत्री नरेंद्र मोदी विश्वाहार भारत 23 कार्यक्रम उद्घाट्य भारतस्य आहार वैविध्ये जगतो निवेशकाः लाभान्विताः भवन्ति। आहार सुरक्षापि विश्वे 21 शताब्दे प्रत्याह्वानम् इव वर्तते। एतेन आहार संस्था स्थापने सुवर्णावकाशाः यथेष्टं विद्यन्ते। भारते स्वाभाविकतया आहार निर्माण संस्करण प्रद्योगे महिलाः अग्रे वर्तन्ते। भारतीय परंपरायां पूर्वजाः आहार संस्करणे संस्कारेषु सहस्राधिक वर्षेभ्यः आहार पद्धतो आयुर्वेदं समन्वयं कृतवन्तः। एतद्वर्षं श्रीधान्यवर्षम् इति जगति आचरन्तो वर्तामहे। श्रीधान्यैः आरोग्य सुरक्षा दृढता च शक्यते। आहारस्य अपव्ययाकरणस्य जीवने रूढीकरणीय।
जीवने रूढेः करणीया। अस्मिन् कार्यक्रमे ग्रामीण प्राद्योगिक मंत्री गिरिराज सिंह, आहार संस्करण मंत्री प्रहलाद सिंह इत्यादयः उपस्थिताः। श्रोतारः निर्वाचनं घोषितम्। इस्लामाबाद पाकिस्तान देशे आगामी वत्सरस्य फेब्रुवरी मासस्य 8 दिनाङ्के सार्वत्रिक निर्वाचनं करिष्यते इति देशाध्यक्ष अरिकल्वे अघोषयत्। इतः प्राक् फेब्रुवरी मासस्य 11 दिनाङ्के निर्वाचनं करिष्यते इति निर्वाचन आयोगेन सर्वोच्च न्यायालयं प्रति सूचना दत्ता वर्तते। परमाध्यक्ष दिनाङ्कं परिवर्त्य 8 दिनाङ्के एव निर्वाचनं भवति इति अघोषयत्। आगस्ट् मासस्य 9 दिनाङ्कात् प्रागेव निर्वाचनं क्रियेत इति अस्ति नियमः इति न्यायवादिगणः आवेदनम् अकरोत्। तीव्रतमम् आर्थिकदौष्ट्यम्। कोचि केरल राज्यम् अधुना तीव्रतमम् आर्थिकदौष्ट्यं सम्मुखीकुर्वन् वर्तते इति वामरङ्ग सर्वकारः उच्चन्यायालयं प्रत्यवदत्। केरल राज्यस्य संचार विभागस्य सञ्चितनिधिं प्रत्यर्पयितुं न्यायालयं प्रति प्रमाणपत्रं राज्य सर्वकारेण समर्पितम्। तस्मिन् पत्रे राज्य सर्वकारेण एषः विचारः प्रस्तुतः। अधुना अस्माकं राज्यम् आर्थिकदुःस्थितौ निमग्नम् अस्ति, अतः सर्वम् अनुदानं सर्वकारीयधनेन एव व्यवस्थापनीयम्। राज्यस्य संचार निगमेन प्रवासोद्यम संचार निगमेन च आर्थिकदौष्ट्यं समीकर्तुं सम्पदः विक्रयणं कर्तुं शक्यते, अथवा स्वसम्पदा भाटकरूपेण दानमपि शक्यम्। अनयोः द्वयोः संस्थयोः आहत्य सहस्रकोटिरूप्यकेभ्यः अधिका सम्पत् विद्यते इति पत्रे सर्वकारेण उक्तमस्ति। सर्वकारः त्वरा परिस्थितो वर्तते इति न्यायालये प्रश्नं प्रति न इति उत्तरं सर्वकारेण अदायत्। श्रोतारः अग्रेसरः। सभा त्यागः कृतः। नवदेहली तृणमूल कांग्रेस पक्षस्य सांसदः महुआ मोइत्रा लोकसभायाः नीति नियम समिति सभातः क्रोधेन बहिरागमत्। तया सह केचन विपक्ष सदस्याः सभात्यागम् अकुर्वन् संसदि प्रश्नं कर्तुं धनस्वीकारस्तु आरोपं महुआ वर्या सम्मुखी कुर्वती अस्ति। अतः प्रकरणस्य विचारणायै समित्या सभा आकारिता वर्तते। परं समितौ मुख्यस्थाः तां प्रति व्यक्तिगतान् असम्बद्धान् च प्रश्नान् पृच्छन् इति महुआ वर्या आरोपयत्। महुआ मोइत्रा वर्यां प्रति लोकसभायाः नीति नियम समितेः अध्यक्षेन पृष्ठाः प्रश्नाः मानवीयाः असम्बद्धाश्च आसन् इति कांग्रेस पक्षस्य सांसद एन उत्तम कुमार रेड्डी अवदत्। मोइत्रायाः बहिर्गमन शमनन्तरमपि समित्या सभानुवर्तिता। न्यायवादिना अनन्तदेहद्रायेण सह व्यक्तिगत सम्बन्धं कर्तयित्वा अहं बहिरागतवती। तदारभ्य द्वेषकारणेन अयम् आरोपः कारिति महुआ वर्या संसदि समितिम् उक्तवती अवर्तत। समितेः अध्यक्षेण पृष्टाः बहवः प्रश्नाः महुआ वर्यायाः देहद्रायेण सह सम्बन्धविषये भाषन्, अतः सा क्रुद्धा अभवत्। श्रोतारः अग्रे सरामः। प्रधानी अभिनन्दत्। नवदेहली श्रीलङ्कादेशस्य विरोधे भारतस्य क्रिकेट क्रीडा समूह महतान्तरेण विजयम् अविन्दत्। अतः प्रधानी नरेन्द्र मोदी भारतदेशस्य क्रीडापटून् अभ्यनन्दत्। विश्वस्तरीय क्रिकेट क्रीडाकूटे भारतीय समूहस्य विजयधावनं कोऽपि अवरोधुं न पारयति इति सः प्राशंसत्। अन्तर्जाले स्वसन्देशे श्रीलङ्का देशं विरुध्य अद्भुत विजयम् आसाद्य भारतीयाः क्रीडापटवः अत्यन्तं दृढतया क्रीडन् भारत समूहाय अभिनन्दनानि इत्यभणित् इति अभाणेत्। श्रोतारः अग्रे सरामः। वनिता हॉकी भारत जयः।
एशियन चैंपियंस ट्रॉफी हॉकी स्पर्धायां भारतस्य वनितागणः अजेयो भूत्वा पूर्वान्तं प्राविशत्। गुरुवासरे प्रवृत्तायां कोरियां विरुद्ध स्पर्धायां 5-0 लक्ष्ये 5-0 लक्ष्यैः जयमोषादयत्। गणस्तरे क्रीडितासु पञ्चस्पर्धासु जयं प्राप्तवान् भारत वनितागणः पूर्वान्ते कोरियागणं विरुद्ध क्रीडिष्यति। श्रोतारः अग्रेसरां लक्ष्यवेधने 55 पदकानि चांगडोन दक्षिण कोरिया। 15 एशियन लक्ष्यवेधन चैंपियनशिप मध्ये भारतम् आहत्य 55 पदकानि समार्ज्य अभियानं समापयत्। भारतं ज्येष्ठविभागे 19 कनिष्ठविभागे 37 पदकानि प्राप्नोत्। शतलक्षवेधकैः 24 अधिक 2 ओलंपिक्स प्यारिस् स्पर्धायै अर्हता सम्प्राप्ता। श्रोतारः अग्रेसरामः राजीव एलान मिलनं ब्रिटन देशे कृतक बुद्धिमत्तायाः शृंखलायां भागी भवितुं केन्द्रमाध्यमतन्त्रज्ञान विभागस्य राज्य सचिव राजीव चंद्रशेखर एक्स यजमान जगतः आद्यं धनिक उद्यमीनम् एलान मस्कम् अमिलत्। एतत् समये तस्य पुत्रस्य मध्यनामधेयं नोबेल प्रशस्ति पुरस्कृतस्य विज्ञानिनः सुब्रह्मण्यं चन्द्रशेखरस्य स्मरणार्थं चन्द्रशेखर इति कृतं ज्ञात्वा अतुष्यत्। परस्परं भावयन्त एव जीवन्ति यूयं देवान् भावयत देवो वो भावयन्ति परस्परं भावयन्तो यूयं परं श्रेयः वाप्स्यथ इति पार्थाय कृष्णोपदेशः। भावयत इत्यस्य वर्धयत इत्यर्थः शंकर भगवत्पादैः वर्णितः। एष एव अर्थो मया वितन्यते परस्परं भावयन्ते एव जीवन्ति न तु दूषयन्तः। ये दूषयन्तो जीवन्ति ते मोघं जीवन्ति। जग्लावण्यं नाशयन्ति च। मनुष्या न सन्ति द्वीपाः द्वीपास्ते यान अभितः समुद्रोऽस्ति। मनुष्य एकाकी न जीवति। कुटुम्बके समाजे वा मनुष्याः जीवन्ति सह वसतिं कुर्वन्ति इति ज्ञेयम्। स्वधर्मे निधनं श्रेयः इति गीतोक्ति। स्वधर्म परमधर्मो वर्तते। परमधर्मो स्वधर्म परमधर्मौ वर्तेते तयोः कतरः श्रेयान् इति पृष्टः कृष्णः ब्रूते। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात्। स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। स्वधर्मं त्यक्त्वा ये परधर्मं प्रविशन्ति ते तु धर्मक्षेत्रे सृजन्ति अराजकताम् एव। सर्वे धर्माः स्वस्वबलीयः त्वं बलीयस्त्वं। सर्वे धर्माः स्वस्वबलीयस्त्वं वर्धयितुं सततं यतन्ते। स्वार्थपरायणाः स्वधर्मानुयायिनां संख्यां विवृत्सन्ति। संख्याबलीयस्त्वं कुटिलराजनीतेः इष्टतम बलात्कारितं धर्म परिवर्तनं धर्मस्य दुरुपयोगै। यो धर्मः सनातनः स पुरुषार्थेषु प्रथमः। परस्परं भावयन्त एव जीवन्ति चेति प्रोच्य सैव मार्गदर्शी भवति। यतोऽभ्युदये निःश्रेयस सिद्धिः स धर्मः इति वैशेषिक दर्शनकृतः कणादस्य वचनं स्मर्यते। श्रोतारा अग्रेसर स्वातन्त्र्यामृत महोत्सवः जनान्दोलनं च जातम्। नवदेहली स्वातन्त्र्यस्य अमृत महोत्सव भारतदेशस्य जनान्दोलनं सञ्जातमिति प्रधानी मोदी अवर्णयत्। सोमवासरे नवदेहल्याः कर्तव्यपथि आयोजिते मम मृत्तिका
मम देशः। कार्यक्रमे प्रधाने सरदार वल्लभ भाई पटेल जयंती दिने कर्तव्य पथोयम ऐतिहासिकाय महायज्ञाय साक्षी संजातः। एकविंशत्योत्तर द्विसहस्रतम वर्षस्य मार्च 12 दिनांके महात्मा गांधी प्रेरणया साबरमती आश्रमे प्रारब्धोऽयम् आजादी का अमृत महोत्सव अद्य समाप्तिं गच्छन् अस्ति। सहस्रदिनावधौ भारतदेशः कोविड आक्रमणं समर्थतया न्यपूनत्। प्रपञ्चस्य पञ्चमो बृहत् आर्थिक वलयो सञ्जातः। चन्द्रयान तृतीय यशः एशियन क्रीडा स्पर्धासु समांतर एशियन क्रीडा स्पर्धासु शताधिक पदकानि च प्राप्य भारतं महत्वपूर्णम् असाधयत्। अपि च वयं राजपथात् कर्तव्यपथे प्रयाणं पूर्तिं कृतवन्तः। दास्यस्य नैकचिह्नानि समार्जितवन्तः। सुभाष प्रतिमा कर्तव्यपथे स्थापिता। सप्तचत्वारिंशदुत्तर द्विसहस्रवर्षावधौ भारतम् अभिवृद्धि प्राप्तुं राष्ट्रं कुर्यात्। अतः अस्माकं प्रयत्नौ संवर्धनीय इति अवदत्। मेरी माटी मेरी देश हुतात्मयोधेभ्यः गौरव समर्पणं कार्य। तदर्थं देशस्य प्रत्येकं कोणतः मृत्तिकां संगृह्य अमृतवाटिका निर्मिता। कर्णाटकतः सार्धैकसहस्रं नागरिकाः कार्यक्रमेऽस्मिन् भागम् अवहन्। श्रोताराग्रे सरामः। श्री गणपति सच्चिदानंद स्वामीभ्यः गौरवाडाक्टरी। मैसूरु कर्नाटक राज्य डॉक्टर गंगूबाई हानगल संगीत प्रदर्शन कला विश्वविद्यानिलयस्य घटिकोत्सवे श्री श्री गणपति सच्चिदानंद स्वामीभ्यः कर्नाटकस्य राज्यपाल थावरचंद गेहलोत वर्यः गौरव डॉक्टरेट पदवीं प्रादात्। भाषमाण राज्यपाल श्री स्वामिनः सकल जीविनां सेवां कल्याणं च लक्ष्यकृत्य प्रपञ्चस्य प्रतिकोणम् आश्रमान् संस्थाश्च संस्थाप्य विविधा योजनाः कार्यरूपे समानय स्वेषां चिकित्सक ध्यान संगीताभ्यां सह प्राचीन वैदिक संप्रदायोज्जीवन कार्यं कुर्वन्तः सन्ति। दत्तपीठं वेदाध्ययनस्य प्रमुखं केन्द्रं जातम्। पूर्वजैः दत्तसङ्गीतं कण्ठशक्तिः जनारोग्याय कथं सहकरोति इति स्वामिनां मार्गदर्शनेन आविष्करणं प्रचलत् अस्ति। प्रकृति संरक्षणाय पक्षी सेवायै च सामान्य कार्ये रताः तेषां समाजमुखी कार्यैः सर्वे स्फूर्तिं प्राप्य जलमूलानां नदीनां जलस्य च संरक्षणाय मिलित्वा कार्यं कुर्याम इति अकथयत्। घटिकोत्सवे कुलपतिः श्री वी नागेश बेट्ट कोटे अध्यापकवृन्दं गण्याः पदवीधराश्च आसन्। श्रोताराग्रे सरामः। मित्राणि अद्यतनीयवार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतं जयतु भारतं। नमो नमः। मित्रों, यदि आप सब समाचार सुनते हैं तो अवश्य वीडियो को लाइक करेंगे, शेयर करेंगे, नोटिफिकेशन बटन को ऑन करेंगे सब्सक्राइब करके। आज के लिए इतना ही मित्रों।